श्रीविष्णुसहस्रनामस्तोत्रम् शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरदवक्त्राद्याः पारिषद्याः परः शतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये व्यासं वसिष्ठनप्तारं शक्तेः पौत्रं कल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात् भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन् नमस्यन् शें च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मो अधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं दैवतानां च भूतानां यो अव्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नामसहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दो अनुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतांशुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियोज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् पूर्वन्यासः श्रीवेदव्यास उवाच ॐ अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रं महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरिति बीजं देवकी नन्दनः स्रष्टेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः शङ्खबृन्नन्दकी चक्रिति कीलकम् शार्ङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामा सामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थं सहस्रनाम जपे विनियोगः अथ ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकतेर्मौक्तिकानां मालाकप्तासनस्थः स्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैर्भ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दिनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः भूः पादौ यस्य नाभिर्व्यदसुरनिलश्चन्द्र
सूर्यौ च नेत्रे करुणावाशाः शिरोध्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनर्खगगो भोगि गन्धर्वदैत्यैः चित्रम् रर्रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहे क्षणं सहारवक्षः स्थलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। श्रीविष्णुसहस्रनामस्तोत्रं स्तोत्रं हरिः ओम्। विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृद् भूतभृद् भावो भूत आत्मा भूतभावनः पूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो अक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्टः स्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभुतस्त्रिककुब्धां पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमनाः सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविद्व्यङ्गो वेदाङ्गो वेदवित् कविः चतुर्दश लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः पञ्चादश भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः षोडश उपेन्द्रो वामनः प्रांशुर्मोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः सत्रः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् मेयात्मा महादृधृक् महेशवासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदां पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः एकविंशतिः अमृत्यु सर्वदृक्सिंहः संधाता संधिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिहा गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः
निमिषो अनिमिषः स्रग्वी वाचस्पतिरुदारधिः। त्रयोविंशतिः। अग्रणीर्ग्रामणीः श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। चतुर्विंशतिः। आवर्तनो निवृतात्मा संवृतः संप्रमर्दनः। अहः संवर्तको वह्निर्निलो धरणिधरः। 25। सुप्रसादः प्रसन्नात्मा विश्वधृग् विश्वभुग्विभुः। सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः। असंख्येयो अप्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः। सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः। वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः। ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः। रुद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः। अमृतांशूद्भवो भानुः शशबिन्दुः सुरेश्वरः। औषधं जगतः सेतुः सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथः पवनः पावनो अनलः। कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः। युगादिकृद्युगावर्तो नैकमायो महाशनः। अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजत्। इष्टो अविशिष्टः शिष्टेष्टः शिखण्डी नाहुषो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः। अपान्निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः। स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः। अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः। अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः। पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत्। महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलः शरभो भीमः समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः। विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः। महीधरो महाभागो वेगवानमिताशनः। उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहः। व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः। परर्धिः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो नय। वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथु। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः। रतुः सुदर्शनः कालः परमेष्ठी परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारः स्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्थोनर्थो। महाकोशो महाभोगो महाधनः। अनिर्विण्णः स्थविष्ठो भूर्धर्मयूपो महामखः। नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः। यज्ञ इज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः। सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः। स्वप्नः स्ववशो व्यापी नैकात्मा नैककर्मकृत्। वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। धर्मगुप्धर्मकृद्धर्मी सदसत्क्षरमक्षरम्। अविज्ञाता सहस्रांशुर्विधाता। कृतलक्षणः एकपञ्चाशत्। गभस्तिनेमिः सत्त्वस्थः। सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो
गोपतिर्गोप्ता ज्ञानगम्यः पुरातन शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो अमृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जयः सत्यसन्धो दाशार्हः सात्वतां पतिः पचासः चतुः जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयो अन्तकः अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदाः स्वाङ्गो अजितः कृष्णो दृढः सङ्कर्षणो अच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः अनन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः 60 सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पृक् सर्वदृग्व्यासो वाचस्पतिरयोनिजः 60 त्रिसामा सामगः सामनिर्वाणं भेषजं भिषक् संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमतांवरः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमाल्लौकत्रयाश्रयः स्वक्षः स्वगः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः अर्थ स्वक्ष उदीर्णः सर्वतश्चक्षुर्निशः शाश्वतस्थिरः भूष्यो भूषणो भूतिर्विशोकः शोकनाशनः अर्थ का सुषष्ट अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः अर्थ कालनेमिनिः वीरः शौर्यः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः अर्थ कालने कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देशवपुर्विष्णुर्विरोनन्तो धनञ्जयः अर्थ ब्रह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्मविवर्धन ब्रह्मविद ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः अर्थ महाक्रमो महाकर्मा महातेजा महोर्गा महाक्रतुर्महायज्वा महायज्ञो महाहवयः अर्थ तर स्तव्यः स्तवप्रियः स्तोत्र स्तुतिः स्तोता रणप्रिया पूर्णः पूरीता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदा वसुप्रदो वासुदेवो वसुर्वसुम्ना हविः अर्थ 75 सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणा शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः श्लोक 76 भूतावासो वासुदेवः सर्वासु निलोन्ला दर्पः दर्पदो द्रुप्तो दुर्धरोथा प्राजितः भूता श्लोक 77 विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिर्व्यक्तः शतमूर्तिः शताननः श्लोक 78 एको नैकः सवः कः किं यत् तत्पदमनुत्तमम् लोकबंधुर्लोकनाथो माधवो भक्तवत्सलः श्लोक 79 सुवर्णवर्णो हेमांगो वरांगश्चंदनांगदी वीरः विषमः शून्यो घीताशीरचलश्चलः श्लोक 80 अमानी मानदो मान्यो लोकस्वामी त्रिलोकधीक सुमेधा मेधजो धन्यः सत्यमेधा धराधरः श्लोक 81 तेजोवरुषो द्युतिधरः सर्वशस्त्रभीता वरा प्रग्रहो निग्रहो व्यग्रो नैक्षृंगो गदागरजः श्लोक 82 चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विदेकपात श्लोक 83 समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमा दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा अर्थ जो श्लोक 84 शुभांगो लोकसारंगः सुतंतुस्तंतुवर्धना इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः अर्थ श्लोक 85 उद्भवः सुंदरः सुंदो रत्नानाभः सुलोचना
अर्को वाजसनः शृंगी जयन्तः सर्वविजयी। श्लोक 86 सुवर्णबिंदुरक्षोभ्यः सर्ववागीश्वरेश्वर। महाहृदो महागर्तो महाभूतो महानिधिः 86। श्लोक 87 कुमुदः कुंद्रः कुंदः पर्जन्यः पावनो नीला। अमृतांशोमृतोपुः सर्वज्ञः सर्वतोमुखः 87। श्लोक 88 सुलभः सुवरतः सिद्धः शत्रुजिच्छत्रुतापना। न्यग्रोधोदुम्बरोश्वत्थश्चाणुरान्ध्रनिषूदनः 8। श्लोक 89 सहस्रार्चिः सप्तजिह्वः सप्ताधाः सप्तवाहना। अमूर्तिरन्घोचिन्त्यो भयकृद्भयनाशनः 1। श्लोक 90 अणुर्बैहत्कृशः स्थूलो गुणभीन निर्गुणो महान्। अधृतः स्वधृतः स्वास्यः प्राग्वंशो वंशवर्धनः। श्लोक 91 भारभृत कथितो योगी योगीशः सर्वकामदा। आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः 91। श्लोक 92 धनुर्धरो धनुर्वेदो दंडो दमयिता दमा। अपराजितः सर्वस्हो नियंता नियमो यमः 92। श्लोक 93 सत्ववान सात्विकः सत्यः सत्यधर्मप्रायणः। अभिप्रायः प्रियार्होर्हः प्रियकृत प्रीतिवर्धनः 93 श्लोक 94 विहायशक्तिर्ज्योतिः सुरुचिर्हुत भुग विभुः। रविर्विरोचनः सूर्यः सविता रविलोचनः 94। श्लोक 95 अनंतो हुद्भुग भुक्ता सुखदो नैकजो गरजः। अनिर्विण्णः सदामर्षि लोकाधिष्ठान भूतः 95। श्लोक 96 सनात्सनात्नतमः कपिलः कपिरव्ययः। स्वस्तिदः स्वस्तिकृत स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः। श्लोक 97 अरौद्रः कुंडली चक्री विक्रम्यूर्जिच्छासना। शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः 97। श्लोक 98 अक्रूरः पेश्लो दक्षो दक्षिणः क्षमिणाम्वरः। विद्वत्तमो विद्भयः पुण्यश्रवणकीर्तनः 98। श्लोक 99 उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। वीरः रक्षणः संतो जीवनः पर्यवस्थितः 99। अनंत रूपो अनंत श्रीर्जित मन्योर्भयापहः। चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिर्भूर्भुवो लक्ष्मीयः सुवीरो रुचिरानंदः। जननो जन्जन्मादिर्भीमो भीमपराक्रमः 101-2। आधार निलोधाता पुष्पहासः प्रजाग्रह। ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः 102। प्रमाण प्राणनिलयः प्राणभृत प्राणजीवना। तत्व तत्वविदेकात्मा जन्ममृत्युजरातिगः 103-2। भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः। यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः 104-2। यज्ञभीद यज्ञकृद यज्ञी यज्ञभुक यज्ञसाधना। यज्ञात क्रुद यज्ञगुह्यमन्नमन्नाद एवच 105। आत्मयोनिः स्वयंजातो वैखानः सामगायना। देवकीनंदनः स्रष्टा क्षितिशः पापनाशनः 106। भिन्नंदकी चक्री शार्ङ्गधन्वा गदाधर। रथांगपाणिरक्षोभ्यः सर्वप्रहरणायुधः 107। वनमाली गदी शार्ङ्गी शिखी चक्रीच नंदकी। श्रीमान नारायणो विष्णुर्वासुदेवोभिरक्षतु 108। श्री वासुदेवो अभिरक्षतु ओम नमते। न्यासः भीष्मोवाच। श्लोक 1 इतिद कीर्तनीयस्य केशवस्य महात्मना। नामना सहस्रं दिव्यानां शेषेण प्रकीर्तितम् 1। श्लोक 2 इद शृणुयान्नित्यं यश्चापि परिकीर्तेत्। नाशुभ प्राप्नुयात् किंचित् सोमुत्रेहच मानवः 2। श्लोक 3 वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत्। वैश्यो धन समृद्धः स्याच्छूद्रः सुखं वाप्नुयात् 3। श्लोक 4 धर्मार्थी प्राप्नुयात् धर्मर्थार्थी चार्थमाप्नुयात्। कामान्वाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजां 4 धर्म। श्लोक 5 भक्तिमान यः सदोत्थाय शुचिस्तद्गतमानसः। सहस्रं वासुदेवस्य नामनामेतत् प्रकीर्तेत् 5 भक्ति। श्लोक 6 यशः प्राप्नोति विपुल न्याति प्राधान्यमेवच। अचला श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम्। श्लोक 7 भयं क्वचिदाप्नोति वीर्यं तेश्च विन्दति। भवत्यरोगो द्युतिमान बलरूप गुणान्वितः 7। श्लोक 8 रोगार्तो मुच्यते रोगाद्बद्धो मुचेत बन्धनात्।
भयान्मुचेत भीतस्तु मुचेतापन्न आपदः श्लोक 9 दुर्गाण्यतित्रत्याशु पुरुषः पुरुषोत्तम स्तुवन्नाम सहस्रेण नित्यं भक्तिस्मनवितः 9 श्लोक 10 वासुदेवाश्रयो मर्त्यो वासुदेवपरायणा सर्व पाप विशुद्धात्मा याति ब्रह्म सनातनम 10 श्लोक 11 वासुदेव भक्तानाम अशुभ विद्यते क्वचित जन्ममृत्युजराव्याधिभ्यं नैवोपजायते श्लोक 12 इमस्तव अधियानः श्रद्धा भक्तिस्मनविता युजेत आत्मसुख शांति श्री धृति स्मृति कीर्तिभिः शब्द श्लोक 13 क्रोधो मात्सर्यं लोभो नाशुभा मतिया भवन्ति कृत्पुण्याना भक्ताना पुरुषोत्तमे श्लोक 14 द्यौः सचन्द्रार्कनक्षत्रा ख दिशो भूर्महोदधिया वासुदेवस्य वीर्येण विधृतानि महात्मनः श्लोक 15 ससुरासुरगन्धर्व स्यक्षोर्गराक्षस जगद्वशे वर्तेद कृष्णस्य सचराचरम् इंद्रियाणि मनो बुद्धिः सत्व तेजो बल धृतिया वासुदेवात्मकान्याहुः क्षेत्र क्षेत्रज्ञ एव 16 श्लोक 17 संस्कृत सर्वागमानामाचारः प्रथम परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः 17 शब्दृशः पित्रो देवा महाभूतानि धात्वा जंगमाजंगम चेद जगन्नारायणोद्भव श्लोक 19 संस्कृत योगो ज्ञान तथा सांख्य विद्याः शिल्पादि कर्मच वेदाः शास्त्राणि विज्ञानमेतत्सर्व जनार्दनात् एको विष्णुर्मद्भूत पृथग्भूतान्यनेक्षा त्रीन लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्व 21 इमस्तव भगवतो विष्णोर्व्यासेन कीर्तित पठेद्य इच्छेत पुरुषः श्रेयः प्राप्तुं सुखानिच 21 श्लोक 22 विश्वेश्वरं जन देवन जगतः प्रभुं व्ययम् भजन्ति ये पुष्कराक्षं ते यान्ति पराभवं 22 श्लोक 23 अर्जुन उवाच पद्मपत्र विशालाक्ष पद्मनाभ सुरोत्तम भक्तानामनुरक्ताना त्राता भव जनार्दन 23 श्लोक 24 श्री भगवानुवाच यो मा नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयः ॐ नम इति श्लोक 25 व्यास उवाच वासनाद्वासुदेवस्य वासित भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोस्तु ते 25 श्लोक 26 पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पंडितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभु श्लोक 27 ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरान्ने श्लोक 28 ब्रह्मोवाच नमोस्त्वनन्ताय सहस्रमूर्ते सहस्रपादाक्ष शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटि युगधारिणे नमः श्वते सहस्रकोटि युगधारणे ॐ नम इति श्लोक 29 संजय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरा तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम शब्द श्लोक 30 श्री भगवानुवाच अन्याश्चिन्तयन्तो माये जनाः पर्युपास्ते तेषा नित्याभियुक्ताना योगक्षेम वहाम्यहं शब्द श्लोक 31 परित्राणाय साधूना विनाशाय च दुष्कृता धर्म संस्थापनार्थाय संभवामि युगे युगे श्लोक 32 आर्ताः विषण्णाः शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्तु श्लोक 33 कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृति स्वभावात् करोमि यद्यत् सकल परस्मै नारायणायेति समर्पय इति श्री विष्णोर्दिव्य सहस्रनाम स्तोत्रम संपूर्णम ओम तत्सदिति।